श्री कृष्ण। हम आज की गीता जयंती और एकादशी का पाठ, अखंड गीता पाठ कृष्ण भगवान जी को समर्पित करते हैं। कृष्ण भगवान जी, आपकी मर्जी, आपकी इच्छा से हो रहा है और आपको ऑफर किया, हमारी गलतियों को माफ करिएगा और आप ही इस अखंड पाठ को करवाइएगा। सबको गीता जयंती की बहुत बहुत बधाइयाँ, एकादशी की भी बहुत बहुत बधाइयाँ। हम शुरू करेंगे कृष्ण भगवान जी की मर्जी से, वही करवा रहे हैं हमसे, वही संपूर्ण करवाएंगे। चलिए बीना भाभी स्टार्ट करिए। बीना भाभी, आप कितने चैप्टर पढ़ेंगे? आप बोलेंगे जैसे रितु भाभी, आप 3-4 कर लेंगे? नहीं, मैं फिर करूंगी, फिर आई ज्वाइन, दिन में ज्वाइन करती हूँ वापस। अच्छा, तो बीना भाभी एक तो मैं 2 चैप्टर और 1 3 कर देती हूँ अभी। अच्छा, फिर आप चैप्टर 1 करिए, फिर रितु भाभी 2-3 करेंगे। अच्छा, ठीक है। हाँ, श्री कृष्ण। श्री ओम कृष्ण। श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ प्रथमो अध्यायः। धृतराष्ट्रोवाच धर्म क्षेत्रे कुरुक्षेत्रे समवेतायुयोत्सव मामकाः पाण्डवाश्चैव किमकुर्वत संजय। संजय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तथा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणामाचार्या महतीं च मुं व्यूढान् द्रुपदपुत्रेण तव शिष्येन धीमता अत्र शूरा महेश्वासा भीमार्जुन समायुधि युयुद्धानो विराटश्च द्रुपदश्च महारथ दृष्टकेतुश्च कीतानः काशीराज्यस्य वीर्यवान् पुरजित् कुन्ती भोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्त उत्तरमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथा अस्माकं तु विशिष्टा ये तानि बोधद्विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जय अश्वत्थामविकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणा सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्मभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य संज्ञन्न हर्षं कुरु विद्ध पितामह सिंहनादं विनक्तक्षै शङ्खं तद्मो प्रतापवान् ततः शङ्खाश्च वीर्यश्च पनवान् खगोमुखः सहसैहाभ्यहन्यन्त स शब्दस्तुमुलोऽभवत् ततस्वेतैर्युक्ते महति स्यन्दने स्थितो माधवः पाण्डवाश्चैव दिव्यो शङ्खो प्रथमतु पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्ज पौण्ड्रं तद्मो महाशङ्खं भीमकर्मावृकोदर अनन्तविजयं राजा कुन्ती पुत्रो युधिष्ठिर नकुलः सहदेवश्च शृगोश मणिपुष्पकौ काशयश्च परमेश्वास शिखण्डी च महारथ दुष्टदुम्नो विराटश्च सात्विकीश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वश पृथिवीपदे सौभद्रश्च महाभाव शङ्खं तद्मो पृथक् पृथक् स घोषो धातराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धातराष्ट्रान् कपिध्वज प्रवर्ते शस्त्रसम्पादे धनुरुद्धं मे पाण्डव ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन वाच सेनयोरुभयोर्मध्ये रथं स्थापयाम्यच्युत यावादेतानि ऋक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानान् वीक्षेऽहं य एतेऽत्र समागताः धातराष्ट्रस्य दुर्बुद्धेर्युद्धे प्रियचिकित्सव अर्जुन वाच संजय वाच
एवमुक्तो ऋषिकेशो गूढाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरुनिति तत्रापश्य स्थितान् पार्थ पृथन्नथ पितामहानाचार्यान् मातुलान् भ्रातान् पुत्रान् पौत्रान् सखींस्तथा स्वशुरान् शुरस्यैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेय सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टो विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेवं स्वजनं कृष्णं युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुख्यं च परिशुष्यति वेपयुश्च शरीरे मे रोमहर्षस्य जायते गाण्डीवं संसृते हस्तात् त्वच्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स जनमाहवे न काञ्चे विजयं कृष्ण न च राज्यं सुखानि च किं नो राजेन गोविन्द किं भोग्यैर्जीवितेन वा येषामर्थे काञ्चिन्तन्नो राज्यं भोगा सुखानि च त इमेव स्थिता युद्धे प्राणां त्यक्ता धनानि च आचार्य पितृपुत्रा तथैव च पितामह मातुला श्वशुरा पौत्रा शाला सम्बन्धिनस्तथा एतान् हन्तुमिच्छामि नोऽस्मि मधुसूदन अपि त्रैलोक्य राजस्य हेतो किन्नु मही कृते निहत्य धातराष्ट्रानाकी प्रीतिशा जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः तस्मान्नार्हा वयं हन्तुं धातराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः श्याम माधव यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्ष्य कृतं दोषं मित्रद्रोहे च पातकं कथं न गेयमस्माभिः पापादस्मान्निवर्तितुं कुलक्ष्य कृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्ष्ये प्रणश्यन्ति कुलधर्मा सनातनः धर्मे नष्टे कुलं कृष्णमद्धर्मो विभवति अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रिय स्त्रीषु दुष्टाशु वाष्णेय जायते वर्णशङ्कर शङ्करो नरकायैव कुलज्ञानं कुलस्य च पतन्ति पितरो हीशां लुप्तपिण्डो ददक्रिया दोषैरेते कुलज्ञानं वर्णशङ्करकारकैः उत्सादन्ते जातिधर्मा कुलधर्माश्च शाश्वता उत्सान कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रुम अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्य सुखलोभेन हन्तुं स्वजनमुद्यता यदि माम प्रतिकारम् अशस्त्रं शस्त्रपाणय धातराष्ट्राणि हन्युस्तन्मे चिन्तरं भवेत् संजय उवाच एवमुक्तार्जुन शङ्खे रथोपस्थौपाविशत् विसृज्य शशरं चापं शोकशब्नेन मानस ओम तत्सदिति श्रीमद्भगवद्गीतासु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमोऽध्यायः श्रीकृष्णार्पणमस्तु हरि ओम तत्सत् हरि ओम तत्सत् हरि ओम तत्सत्। ओम श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः। संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदन। श्रीभगवानुवाच कुत्सवाकश्मलमिदं विस्मये समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकर्म अर्जुन क्लेब्यं मास्मगम पार्थ नैतत्त्व उपपद्यते क्षुद्रं हृदय दौर्बल्यं त्वत्तोत्तिष्ठ परं तप। अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन इषुभित्तति योत्स्यामि पूजाः वरिसूर्धन गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं दैक्ष्यमपीह लोके हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्दिन्नो कतरन्नो गरीयो यद्वा जयेम यदि वा नो जयेयु यानेव हत्वा न जिजीविषाम स्तेव स्थिता प्रमुखे धार्तराष्ट्रः कार्पण्यदोषोपहतः स्वभाव पृच्छामि त्वां धर्मसमूढचेतः यच्छ्रेयस्यानिश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधिमां तां प्रपन्नं न हि प्रपश्यामि ममानुपद्यात् यच्छोकमुक्षोषणमिन्द्रियाणाम् अवाप्य भूमा वसपत्कृतं राज्यं सुराणामपि चाधिपत्यम्। संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेश परं तप न योत्स इति गोविन्दं मुक्त्वा तूष्णीं बभूवः तमुवाच ऋषिकेश प्रहसिन्नव भारत
सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच अशोषान् शृण्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासो न गतासूंश्च नानुशोचन्ति पण्डितः न त्वेवाहं जातु नासे न त्वं नेमे जनाधिपा न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्ति धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदा आगमापायिनो नित्यं संस्थास्तिक्षव भारत यं हि न व्यथयन्त्येते पुरुषं पुरुषर्भः समदुःखसुखं धीरं सौमृत्वाय कल्पते नासतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोस्त्वन्यौस्तत्त्वदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वमिदं ततं विनाशं न व्यवस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहा नित्यसोक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्मायुध्यस्व भारत य एनं वेति हन्तारं यश्चैनं मन्यते हतम् उभौ तो न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन्नायं भूत्वा भविता वा न भूयः अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं य एनमज्जव्ययम् कथं सत्पुरुषः पार्थं कं घातयति हन्तिकं वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णा नन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेद्यन्त्यापो न शोषयति मारुतः अच्छोदो यमदाह्यो यमक्लेद्यो शोष्य एव च नित्यसर्वगतस्थानो रचलोऽयं सनातनः अव्यक्तो अमचित्यो अवविकार्य अमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाभावो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्यु ध्रुवं जन्म मृतस्य च तस्मादपरिहार्यर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधयानन्य तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनामाश्चर्यवदति तथैव चान्य आश्चर्यवच्चैनमन्य शृणोति श्रुत्वाप्यैनं वेद न चैव कश्चित् देहि नित्यमुवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्मपि चावेक्ष न विकम्पितुमर्हसि धर्मोऽधियुद्धय श्रेयो क्षत्रियस्य न विद्यते यदृच्छा चोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रिय पार्थ लभन्ते युद्धमीदृशम् अथ चैत्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति त्यव्ययाम् सम्भावितस्य चाकीर्तिं मरणादरिच्यते भयादृणादुपरतं मत्स्यते तां महारथा येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् अवाच्यवादांश्च बहून् विद्यन्ति तवाहितः निन्दन्तस्तस्त्वं सामर्थ्यं तथो दुःखतरं नु किम् हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चय सुखदुःखे समे कृत्वा लाभालाभो जयाजयो तथो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि एषा ते विहितः साङ्ख्ये बुद्धियोगे त्विमां शृणु बुद्धा युक्तो यथा पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमणो शास्ति प्रत्वायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिरेकेः कुरु नन्दन बहुशाखाहानाच्च बुद्धयो व्यक्तिसायिनां यामिमां पुष्पितां वाचं प्रवदन्ति विपक्षितः वेदवादरता पार्थ नान्यदस्ति निवादिनः कामात्मनः स्वर्गपर जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगेश्वर्यगतिं प्रति भोगेश्वर्यप्रसक्तानां तयापहतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्यविषय वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यस्वक्तस्थो निर्योक्षेम आत्मवान् यावानर्थ उत्पाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्रह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतु भूर्मा ते सङ्गो स्वकर्मणि योगस्थ कुरु कर्माणि सङ्घं त्वक्ता धनञ्जय सिद्धयो समो भूत्वा समन्त्वयोग उच्यते दूरेण ह्यावरं कर्म बुद्धियोगा धनञ्जय बुद्धो शरणमन्विच्छ कृपणाफलहेतवा बुद्धियुक्तो जहातेह उभे सकृत दुष्कृते तस्माद् योगाय युज्यस्व योगकर्मसु कौशलं कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः
जन्मबन्धविनिर्मुक्त्वा पदं गच्छन्तनाययम् यदा ते मोहकलिलं बुद्धिव्यर्तितरिष्यति तदा गन्तासि निर्वेद्यं श्रोत्रव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थायस्ति निश्चला समाधावचला बुद्धिः तथा योगमवाप्स्यसि। अर्जुन उवाच स्थितप्रज्ञस्य क्या भाषा समाधिस्तस्य केशव स्थितत्तदि किं प्रभाषेत किमासीत् व्रजेत किम्। श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदुच्यते दुःखेष्णु निनुग्रमना सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते यः सर्वत्राभिस्त्रेहस्त तत्प्राप्य शुभाशुभम् नाभिनन्दन्ति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कूर्मोऽज्ञानीव सर्वशः इन्द्रियाणीन्द्रियार्थभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषय विनिवर्तन्ते निराहारस्तदेहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यापि कौन्तेय पुरुषस्य विपक्षितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गेषुपजायते सङ्गास्तजायते कामात् कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहास्तमविस्मृतिभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तैस्तु विषयानिन्द्रियाश्वरन् आत्मवश्ये विधीयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिर्पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्ति शान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मानो विधीयते तदस्य हरति प्रज्ञां वायुर्नाविमगाम्यसि तस्मादस्य महाभावो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थभ्यस्तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागृति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुने आपूर्यमानमचलप्रतिष्ठं समुद्रमाप प्रविशन्ति यद्भुत् त्वत्त्वकामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान्य सर्वानुप्राशान्ति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा ब्राह्यस्थितिः पार्थ नैनं प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणं मृच्छति। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे सांख्ययोगो नाम द्वितीय अध्याय। हरि ओम तत्सत् हरि ओम तत्सत् हरि ओम तत्सत्। ओम श्री परमात्मने नमः। अथ तृतीयोऽध्यायः। अर्जुन उवाच जायसि चेत कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्माणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं पद निश्चित्य येन श्रेयोऽहमान्युभम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भे नैष्कर्म्य पुरुषुश्रुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते ह्यावशः कर्म सर्वे प्रकृतिजे गुणे कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचार स उच्यते यस्थित्व इन्द्रियाणि मनसा नियम्बा भरतर्जुन कर्मेन्द्रिय कर्मयोगमसक्तः स विशिष्यते नियतं कुरु कर्म त्वं कर्मज्यायो ह्यकर्मणा शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः यज्ञार्थात् कर्मणो नेत्र लोकोऽयं कर्म बन्धन तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर सह यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वमेषवोऽस्तित्व कामधुक् देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयपरमवाप्स्यसत् इष्टान् भोगानि वो देवा दास्यन्ते यज्ञभाविता तेत्यत्यान् प्रदयायेभ्यो यो भुक्तेस्तेन एव स यज्ञशिष्टाशिनः सन्तो मुचन्ते सर्वकिल्बिषे भुजन्ते ते त्वगं पापं पापाये पच्यनात्यकारणात् अन्नाद् भवति भूतानि परजन्नन्नाद सम्भवः यज्ञाद् भवति परजन्यो यज्ञकर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवम् तस्मात् सर्वगतं ब्रह्मं नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति ह ये
अघायुरिन्द्रियारामो मोघं विवार्थ स जीवति यस्तत्त्वमतिरेव स्याद्धमृतस्य मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृते नाथो न कृतनेह कश्चन न चास्य सर्वभूतेषु कश्चिद्व्याप्रश्रयः तस्मादसत सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः कर्मण्येव हि संसिद्धिमास्थिता जनकादय लोकसङ्ग्रहमेवापि सम्पश्य कर्तुमर्हसि यद्यादाचरति श्रेष्ठस्तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तन्दुनुवर्वर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानावाप्तमवाप्तव्यं वर्त एव च कर्मणि यदि ह्यायं न वर्तेयं जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः उत्सिदेयुरिमे लोक न कुर्यां कर्म चेदहं शङ्करस्य च कर्ताशामुपहान्यम् इमः प्रजा सक्ता कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्वान् विद्वांस तथा शक्तिर्चिकीर्षुर्लोकसङ्ग्रहम् न बुद्धिभेदं जनयेदज्ञानां कर्म संहिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तसमाचरन् प्रकृते क्रियमाणानि गुणे कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाभावो गुणकर्म विभागयो गुणागुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृते गुणसम्मूढा सजन्ते गुणकर्मसु तां कृत्स्नविदो मान्मन् कर्ता कृत्स्नविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्य धात चेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः ये मे मतमिदं नित्यमनुतिष्ठन्ति मानवः श्रद्धावन्तो न सूयन्तो मुचन्ते तेऽपि कर्मभिः ये त्वदभसूयन्तो नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढास्तान् विद्धि नष्टान् चेतसः सदृशं चेष्टते स्वस्य प्रकृते जानवानपि प्रकृतिं यान्ति भूतानि निग्रहं किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषो व्यवस्थितौ तयोर्न वशमागच्छेतौ हास्य परिपन्थिनौ श्रेयां स्वधर्मो विगुण परधर्मात् सुनुष्ठितात् स्वधर्मे निधनं श्रेय परधर्मो भयावहः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पूरुषः अन्निच्छन्नपि वार्ष्णेय बलादेव नियोजितः श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भवः महाशनो महापाप्मा विद्वेनमिनवैरिणं धूमेनाव्रियते वह्निर्भादर्शो मलेन च यथोल्बेनावृतो गर्भस्तथा देनेमवावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पुरेणानलेन च इन्द्रियाणि मनोर्बुद्धिर्स्याधिष्ठानमुच्यते एते विमोहयत्वेष ज्ञानमावृत्य देहिनं तस्मात् इन्द्रियैर्नान्यद्यो नियं भरतर्षभ पाप्मानं प्रजहिह्योनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि परायन्यु इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धियो बुद्धे परतस्तु सः एवं बुद्धे परं बुद्ध्वा संस्तभ्यामात्ममात्मना जहि शत्रुं महाभावो कामरूपं दुरासदम् ओम तत्सत् श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मयोगो नाम अध्याय। सरोज भाभी चैप्टर 4 पढ़ लीजिए। श्री आज ने श्री द श्लोका ओपन द बुक। Let's open. ओम श्री परमात्मने नमः। अथ चतुर्थोऽध्यायः। श्री भगवान उवाच इमं बिभस्वते योगं प्रक्तवान् हम वयं बिभस्वानमनैव प्राह मनुरिक्ष कवे ब्रवीत् एवं परं परप्राप्तम् इमं राजर्षयो विदुः सकाले नेह महता योगनष्टः परन्तप स एवं मया तद्य योगः प्रक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं हेतुदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्धि जानीयं त्वमादौ प्रोक्तवानिति। श्रीभगवान् उवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान् सह्यहं वेद सर्वाणि न त्वं वेद परन्तप अजोऽपि सन्मे आत्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वां दृष्टाय सम्भवाय ममाय
यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तानात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतं धर्म संस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यमेव एवेति तत्त्वतः तप्तदेहे पुनर्जन्म नेति मामति स अर्जुन वीतराग भयो क्रोध मन्मया मामुपाश्रिता वीतराग भयो क्रोध मन्मया मामुपाश्रिता बहवः ज्ञानतपसा पूता मद्भावमागताः ये एता मां प्रपद्यन्ते तान् तथैव भजाम्यहं मम वर्तानो वर्तन्ते मनुष्याः पार्थ सर्वशः काञ्चन्तः कर्मणं सिद्धिं यजन्ते इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मज चतुर्वर्णं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्धय कर्तारमभयम् न मां कर्माणि लिम्पन्ते न मे कर्मफले स्पृहा इति मां यो विजानाति कर्मभिर्न स विद्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुख्यभिः कुरु कर्मेव तस्मात् त्वं पूर्वतरं कृतं किं कर्मोति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज ज्ञात्वा मुख्यसे शुभात् कर्मणो ह्यपि बुद्धव्यं च विकर्मणः अकर्मणश्च बुद्धव्यं गहना कर्मणो गतिः कर्मण्ये कर्म यः पश्येद कर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्न कर्म कृतम् यस्य सर्वे समारम्भा कामसङ्कल्प विवर्जिताः ज्ञानाग्निग्ध कर्मणं तमाहुः पंडितं बुधाः त्यक्त्वा कर्म फलासंगं नित्यतृप्तो निराश्रयः प्रवृत्तोऽपि नैव कश्चित् करोति सः निराशी निर्यतचित्तात्मा त्यक्तः सर्वपरिग्रहः शरीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छाला सद्भासन्तुष्टो द्वन्द्वतीतो विमत्सरः समः सिद्धो च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविर्ब्रह्मणो ब्रह्मणाहृतं ब्रह्मेव तेन गन्तव्यं ब्रह्म कर्म समाधिना देवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्मज्ञो परे यज्ञं यज्ञेनैव अजुभति श्रोत्रादीनीन्द्रियाण्यज्ञ संयम्याग्निषु जुभति शब्दादीन विषयानन्य इन्द्रियाग्निषु जुभति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयम योगज्ञो जुभति ज्ञानदीपते द्रव्ययज्ञस्तपोयज्ञ योगयज्ञस्तथा परे शोधायज्ञाश्च यानयः संसितव्रताः आपने जुहति प्राणं प्राणपानं तथा परे प्राणपान गतिरुद्ध्वा प्राणायाम परायणाः अपरे नियतहार प्राणेषु जुभति सर्वेप्यते यज्ञविदो यज्ञख्यापितकल्मषः यज्ञशिष्टामृतो भुजो यान्ति ब्रह्म सनातनं नायं लोको सत्य यज्ञस्य कृतोऽन्यः कुरु सत्तमम् एवं बहुविधा यज्ञ वितता ब्राह्मणो मुखे कर्मजान् विद्धि तान् सर्वनेवं ज्ञात्वा विमोक्ष्यसे श्रेयन् द्रव्यं मयाध्यज्ञ जज्ञान यज्ञः परन्तप सर्वं कर्मखिलं पार्थ ज्ञाने परिसमाप्यते तद्धिधि प्राणिपातेन परिप्रेषेण
या उपद्रक्ष्यन्ति ते यानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहमेवं यस्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृतामः सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि यथ्यधांसि समिद्धोऽग्निर्भस्मात् कुरुतेऽर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगः संसिद्धिकालेनात्मनि विन्दति श्रद्धवा लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्धा परं शान्तिम् अचिरेणाधिगच्छति यज्ञश्च श्रद्धनश्च यस्यात्मा विनश्यति नायं लोकस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तकर्मणं ज्ञानसञ्छिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नान्ति धनञ्जय तस्मादज्ञानसम्भूतं हेतस्थं ज्ञानसिनात्मनः चित्तेनं संशयं योगमातिष्ठोत्तिष्ठ भारत। ओम तत्सदिति श्रीमद्भागवत गीता उपनिषत्सु ब्रह्म विद्या योग शास्त्र श्री कृष्ण अर्जुन संवादे ज्ञान कर्म संन्यास योगो नाम चतुर्थोऽध्याय। हरि अनुजा आंटी आशा भाभी पहले करती है, फिर आप कर लीजिएगा। थैंक यू। आशा भाभी आप पढ़ लीजिए चैप्टर 5। हाँ चैप्टर 5। हाँ, जय श्री कृष्ण दीदी। जय श्री कृष्ण। ओम श्री परमात्मने नमः। श्रीमद् भगवद गीता अथ पंचमोऽध्यायः। अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च संशसे यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्री भगवान् उवाच सन्न्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते। ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। सांख्ययोगौ पृथग् बाला प्रवदन्ति न पण्डिताः एकमप्यास्थितं सम्यक् उभयोर्विन्दते फलम् सत्साङ्ख्यै प्राप्यते स्थानं तदोर्गैरपि गम्यते एकं साङ्ख्यै च योगै च यः पश्यति स पश्यति सन्न्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् न गच्छन् स्वपंश्वसन् प्रलपन् विसृजगृह्णन् नुन्मिषन्निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा कायेन मनसा बुद्धया केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वा शुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वसे
नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वन्न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तज्ज्ञानं येषां नाशीतमात्मनः तेषामादित्यवज्ञानं प्रकाशयति तत्परं तद्बुद्धयस्तदात्मानस्तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः विद्या विनशय सम्पन्ने ब्राह्मणे हस्तिनि शुनि चैव स्वपाके च पण्डिताः समदर्शिनः इहैव तैर्जितः सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न प्रहृष्येत् प्रियं प्राप्य नो द्विजेत् प्राप्य चाप्रियं स्थिरबुद्धिसम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः ब्राह्म्यस्पर्शे सत्तात्मा विन्दत् यात्मनि यत् सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते ये हि संस्पर्शजा भोगा दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः योऽन्तः सुखोऽन्तराराम तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं त्रिशयशीनकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणो वर्तते विदितात्मनां स्पर्शोन् कृत्वा बहिर्बाह्याश् चक्षुश्चैवान्तरे भ्रुवोः प्राणापानो समो कृत्वा नासायन्तरचारिणौ यतेन्द्रियमनो बुद्धिर्मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधो यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मसन्न्यासयोगो नाम पंचमोऽध्यायः। हरि ओम तत्सत हरि ओम तत्सत हरि ओम तत्सत। अनुजा आंटी चैप्टर 6। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ षष्ठोऽध्यायः। श्रीभगवानुवाच अनाश्रितकर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्चाक्रियः यं सन्न्यासमिति प्राहुर्योगं तवं विधि पाण्डव न ह्याश्रितसंकल्पो योगी भवति कश्चन आरुरुक्षोर्मुनिर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव क्षमः कारणमुच्यते यदा हिनेन्द्रियार्थेषु न कर्मस्वनुषज्जते
सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते उद्धरेदात्मनात्मानं नात्मानम् साधयेत् आत्मैव ह्यात्मनो बन्धुरात्मैव रिपुरात्मनः बन्धुरात्मा मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहिता शीतोष्णसुखदुःखेषु तथा मानापमानयो ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रिय युक्त इत्युच्यते योगी समलोष्टाश्मकांश्चन सुहृन्मित्रार्युदासीन मध्यस्थद्वेषबन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जित सततमो आत्मनं रहसि स्थितः एकाकी यत् चित्तात्मा निराशीरपरिग्रह शुचो देशे प्रतिष्ठाय स्थिरमासनमात्मनः नात्युच्छ्रितं नातिनीचैः चैलाजिनकुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यत् चित्तेन्द्रियक्रियः उपविश्यासने युञ्जात् योगमात्मविशुद्धये समं कायशिरोग्रीवं धारयत् न चलं स्थिर समप्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभिर्ब्रह्मचारी वृते स्थितः मनः संयम्य मच्चित्तो युक्त आसीत् मत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति नात्यस्तु योगोऽस्ति नात्यश्नस्तस्तु योगोऽस्ति न चैकान्तमनश्चलतः न चाति स्वप्नपशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनीयतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तदा यथा दीपो निवातस्थो नेङ्गते सोपमा स्मृता योगिनो यत् चित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्धै योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमात्यन्तिकं यत् तद्बुद्धिग्राहमतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः यैलं लब्ध्वा चापरलाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःखसंयोग वियोगयोग संजिनां स निश्चयेन योगयुक्त
सॉरी 10th चल रहा था ना। योगी युञ्जित सततम् आत्मन् रहसि स्थितः एकाकी यत चित्तात्मा निराशीर परिग्रह शुचो देशे परतिष्ठाय स्थिरमासनमात्मनः नात्युच्छिन्नं नातिनीचं चैलाजिनकुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यच्चित्तेन्द्रियक्रियः उपविश्यासने युञ्जाद् योगमात्मविशुद्धये समकाय शिरोग्रीवन् धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वन् दिशश्वानवलोकयन् प्रशान्तात्मा विगतिभिर्ब्रह्मचारी वृते स्थितः मनः संयम्य मच्चित्तो युक्त आसीत् मत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिनिर्वाणपरमां मत्संस्थामधिगच्छति नात्यस्तु योगोऽस्ति न चैकान्तं मनश्नतः न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येव वातिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तदा यथा दीपो निवातस्थो नेङ्गते सोपमा स्मृता योगिनो यत् चित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यान्नात्मनि तुष्यति सुखं मत्यान्नितिकं यत्तद् बुद्धिर्ग्राहं मतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चरति तत्त्वतः यल्लब्ध्वा चापरं लाभं मन्यते नास्तिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःखसंयोग वियोगसंजितम् स निश्चयेन योक्तत्यो योगो निर्विण्णचेतसा प्रभावान् कामान् त्यक्त्वा सर्वान् शेषतः मनसेवेन्द्रियग्रामं विनियम्य समततः शनैः शनैः रूपरमेद बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनश्चञ्चलमस्थिरम् ततस्ततो नियम्येतद् आत्मन्येव वशं नयेत् प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तजसं ब्रह्मभूतकल्मषम् युञ्जन्नैवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तसुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि
ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनम् यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वदा वर्तमानोऽपि स योगी मयि वर्तते आत्मोपयेन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिरम् चञ्चलं हि मनः कृष्ण प्रमाथि बलवदृहम् तस्याहं निग्रहं मन्ये वायोरिव दुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते असंशयात्मना योगो दुष्प्राप्य इति मे मतिः वश्यात्मानं तु यतता शक्यो वाप्तुम् उपायतः अर्जुन उवाच अयति श्रद्धयोपेतो योगाच्चलितमानसः अप्राप्य योग्यसंसिद्धिकां गतिं कृष्ण गच्छति कच्चिनो भयविभ्रष्टश्छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणोपथि एतमन्ये संशय कृष्ण चेत्तुमर्हस्य शेषतः त्वदन्यसंशयस्यास्य चेता न ह्युपपद्यते श्रीभगवानुवाच पार्थ नैवेहं नामुत्रं विनाशस्तस्य विद्यते न हि कल्याणकृतस्मिद् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतान् लोकान् उषित्वा शाश्वती समा शुचीनां श्रीमतां गेहे योगाभ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्विदुर्लभतरं लोके जन्म यदीश्वरम् तत्प्रतं बुद्धिसंयोग लभते पौर्वदेहिकं यत् ते च ततो भूयः संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि सः जिज्ञासुरपि योग्यस्य शब्दब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्धिकिल्बिषः अनेकजन्म संसिद्ध ततो यान्ति परां गतिम् तपस्विभ्योऽधिको ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यः स्वाधिको योगी तस्माद् योगी भवार्जुन योगिनामपि सर्वेषां मद्यत्तेनान्तरत्मना श्रद्धावान् भजते यो मां समे युक्ततमो मताः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे
श्री कृष्ण अर्जुन संवादे आत्मसंयम योगो नाम षष्ठोऽध्यायः। ओम श्री कृष्णां परमस्तु। हरि ओम तत्सत्। हरि ओम हरि ओम तत्सत। कीर्तना मैम, Yes, ma'am. Shri Krishna. श्री कृष्ण चैप्टर 7। ओम श्री कृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता अथ सप्तमोऽध्यायः। ज्ञानविज्ञानयोगः। श्रीभगवानुवाच मय्या सक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। ज्ञानं तेहं सविज्ञानम् इदं वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयोऽन्यज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चिद्यदति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः कं मनो बुद्धिरेव च अहङ्कार इति यं मे भिन्ना प्रकृतिरष्टधा। अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे पराम्। जीवभूतां महाबाहो ययेदं धार्यते जगत् योत एतद्योनीनि भूतानि सर्वाणीत्युपधारय। अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। रसोऽहमप्सु कौन्तेय प्रभास्मि शशि सूर्ययोः। प्रणवः सर्ववेदेषु शब्दः के पौरुषं ऋषु। पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ। जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं। बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं। बलं बलवतां चाहं कामरागविवर्जितं। धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभा। ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि। त्रिभिर्गुणमयैर्भावैरेभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। दैवी हेषा गुणमयी मम माया दुरत्यया। मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते। न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमाः। माययापहृतज्ञाना आसुरं भावमाश्रिताः। चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन। आर्तो जिज्ञासुरर्तार्थी ज्ञानी च भरतर्षभा। तेषां ज्ञानी नित्ययुक्ता एकभक्तिर्विशिष्यते। प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः। उदारा सर्व एवैते ज्ञानी त्वात्मैव मे मतम्। आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम्। बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते। वासुदेवः सर्वमिति समहात्मा सुदुर्लभः। कामैस्तैर्हृतज्ञानाः प्रपद्यन्तेऽन्यदेवताः। तं तं नियममास्ताय प्रकृत्या नियता स्वया। यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विदधाम्यहम्। सतया श्रद्धया युक्ता तस्याराधनमीहते। लभते च ततः कामान् मयैव विहितान् हितान्। अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसाम्। देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि। अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः। परं भावमजानन्तो मामव्ययमनुत्तमम्। नाहं प्रकाशः सर्वस्य योगमाया समावृतः। मूढोऽयं नाभिजानाति लोको मामजमव्ययम्। वेदाहं समतीतानि वर्तमानानि चार्जुन। भविष्यानि च भूतानि मां तु वेद न कश्चन। इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत।
सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप तेषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नामध्यात्मं कर्म चाखिलम् साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः ॐ तत्सत् इति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः हरि ओं तत्सत् हरि ओं तत्सत्। रंजिता भाभी, चैप्टर 8। रंजिता भाभी, हंस आंटी आप करेंगे चैप्टर 8? आप म्यूट है हंस आंटी। ठीक है। हाँ जी। श्री परमात्मने नमः। अथाष्टमोऽध्याये अर्जुन उवाच किम तद् ब्रह्म किम ध्यात्मं किम कर्म पुरुषोत्तमः अधिभूतं च किम प्रोक्तमधिदैवं किम मुच्यते अधियज्ञे कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाण काले च कथं योग ज्ञेयोऽसि नित्यात्मभिः। श्री भगवानुवाच अक्षरं ब्रह्म परम स्वभावो ध्यात्म मुच्यते भूता भावोद्भव करो विसर्ग कर्म संजिता अधिभूतं शरो भावा पुरुषस्य चाधिदैवतम् अधियज्ञो हमेवात्र देहे भ्रतां वरः अंतकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति सा मद्भावं याति नास्ति यत्र संशयः यं यं वापि स्मरन् भावं ते जत्यन्ते कलेवरं तमः वैति कौन्तेय सदा तद्भाव भावितः तस्मात् सर्वेषु कालेषु माम् अनुस्मर युद्धे च मय प्रीतः मनो बुद्धिर्मामे वैश्यस्य संशयम् अभ्यासे योगयुक्तेन चेतसः नाने जगामिनः परमं पुरुषं दिव्यं याति प्रथानुचिन्तयन् कविं पुराण मनुशासितार मनोरीणां समुस्मरेद्य सर्वस्य धातार मचिन्तय रूप मद्यवर्णं तमसः परस्तात् प्रयाण काले मनसाचलेन भक्त्या युक्त योग बलेन चैव गुरुवोर्मध्ये प्राणमावेश्य सम्यक् स तं परं पुरुषमैति दिव्यं यदक्षरं वेद विदो वदन्ति विशन्ति यद्यत्तयो वीतरागा यदि च छन्तो ब्रह्मचर्यं चरन्ति तते पदं संग्रहेण प्रवश्यसे सर्वद्वाराणि संयम मनोरिद्धि निरुद्ध्य च मूर्धान्याध्यात्मनः प्राणमासितो योगधारणाम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम् अनन्य यः चेतः सत्तं यो मां स्मृति नित्यस्य तस्याहं सुलभा पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालये मशाश्वतं नापनुवन्ति महात्मानः संसिद्धि परमां गतः अभ्रम भुवनाल लोका पुनरावर्तिनोऽर्जुनः मामुपेत्य कौन्तेय पुनर्जन्म न विद्यते सहस्रयुग पर्यंत मर्यद ब्रह्मणो विदु रात्रिम युग सहस्रानां ताम तेहो रात विदो जना अव्यक्ताद् वयक्त्य सर्वा प्रभवन्तये धरागमे रात्रियागमे प्रलीयन्ति तत्रै वावयक्त संगके भूतग्राम सा एवायं भूत्वा प्रलीयते रात्यागमे वश्य पात प्रभुवते हरागमे प्रस्य तस्मातु भावो नयो व्यक्तात् सनातना यः सा सर्वेषु भूतेषु नश्यतस्तु न विनश्यति।
अव्यक्तोऽक्षरः इत्युक्तः महाहु परमां गतिं यम प्राप्य न निर्वर्तन्ते तद्धामं परमं मम पुरुषा सह परः पार्थ भयत्या लभ्यस्य तव नन्या यस् यान्तः स्थानि भूतानि येन सर्वमिदं ततं यत्र काले तव नावृत्तिमावृत्तिं चैव योगिनः प्रयातः यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतितिरः शुक्ल षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः धूमो रातिस्तथा कृष्णा षण्मासा दक्षिणायनं तत्र चान्द्रमसं ज्योति प्राप्य निवर्तते शुक्ल कृष्णे गति येते जगत शाश्वते मते एकया यात जना वृत्ति मन्ये या वृत्ते पुनः नैते श्रुति पार्थ जनान् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुनः वेदेषु यज्ञेषु तपःसु चैव दानेषु युक्त पुण्यफलं प्रतिष्ठम् अत्येति तव 40% हो गया। तत्व सर्वमिदं विदित्वा योगी पदं स्थानुमुपैति चाध्यम् ओम तत्सिद्धि श्रीमद्भगवत गीता उपनिषदु ब्रह्म विद्यायां योगशास्त्रे श्री कृष्णार्जुन संवादे अक्षर ब्रह्म योगे नामाष्टमोऽध्याय। रंजीता भाभी आप हैं चैप्टर 9। सुनीता आंटी आप करेंगे? अच्छा रंजीता भाभी आप आ गए। चैप्टर 9 रंजीता भाभी। वो कर रही क्या? नहीं तो मैं करूँ क्या? हाँ हाँ ठीक है मम्मी आप पढ़ लो चैप्टर 9। ठीक है। हेलो वंदना। हाँ जी आंटी। हाँ मेरी तबीयत ठीक नहीं है, मेरा गला बंद है। चाबी दीजिए ना। कुछ नहीं सुन रहा है। वंदना मेरी तबीयत ठीक नहीं है। अच्छा ठीक है मेरी तबीयत ठीक नहीं है, मेरा गला बंद है। ओके आंटी टेक ओम श्री परमात्मने नमः। अथ नवमोऽध्यायः। श्री भगवानुवाच इदं तु ते गृहतं प्रवक्ष्याम्य न सूयवे ज्ञानं विज्ञानसंहितं यज्ञात्वा मोक्ष्यसे शुभत् राजविद्या राजगृहं पवित्रमिदमुत्तमं प्रत्यक्षाभगं धर्म्य सुसुखं कर्तुमव्ययम् अश्रद्धाचाना पुरुषा धर्मस्यास्य परन्तप अप्राप्य मा निवर्तन्ते मृत्युसंसारवर्तमनि मया ततमिदं सर्वजगद् व्यक्तमुक्तिना मस्थानि सर्वभूतानि न चाहं ते स्वस्थितः न च मस्थानि भूतानि पश्य मे योगमेश्वरम् भूतभुम्न च भूतस्थ मामात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुर्सर्वत्र गो महान् तथा सर्वाणि भूतानि मस्थानि इत्युपधारयः सर्वभूतानि कौन्तेय प्रकृति यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विश्रुताम्यहम् प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नमवंश प्रकृतेर्वशात् न च मातानि कर्माणि निवर्धन्ति धनञ्जय उदासीनवदासीनमसक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरं हेतुनानेन कौन्तेय जगद्धि परिवर्तते अवजानन्ति मामूढा मानुषीतनुमाश्रितं परं भावमजानन्त मम भूतमहेश्वरं मेधासामो
कर्माणो मोहज्ञान विचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहनीं श्रिताः महात्मानस्तु मा पार्थ देवीं प्रकृतिमाश्रिताः भजन्त्येनन्यमानस ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तं मां यतन्तश्च दृढव्रताः नमस्यन्तस्य मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्केन बहुधा विश्वतोमुखम् अहं कृतः रहं यज्ञ स्वाधाहमहमौषधम मन्त्रहमहमेवाज्य महमग्निरहं श्रुतं पिताहमस्य जगतो माता धाता पितामहः वेदं पवित्रमोङ्कार ऋक्सां यदुरेव च गतिर्भता प्रभु साक्षी निवास शरणं सुहृत् प्रभव प्रलयस्थानं निधानं विजयमव्ययम् नापाम्यहं वर्ष निर्गुहा मृत्युजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन त्रिवैद्या मां सोमपा भूतपापा यज्ञरिष्ट्वा स्वविदितं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोके मसरन्ति दिव्यान् दिवि देवभोगान् तं भुक्त्या स्वर्गलोकं विशालं क्षीणपुण्ये मर्त्यलोकं विशन्ति एवं त्रयीधर्ममनो प्रपन्ना गतागतं कामकामा लभन्ते अनन्याश्चिन्तयन्तो मा ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेम वहाम्यहम् यप्यन्ते देवता भक्ता यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यज्ञन्ते विधिपूर्वकम् अहं हि सर्वयज्ञानां भक्ता च प्रभुरेव च न तु मामभिजानन्ते तत्त्वेनातश्च वन्ति ते यान्ति देवव्रता देवान् पितॄन्यान्ति पितृव्रताः भूतानि यान्ति भूतेज्या यान्ति मज्याजिनोऽपि माम् पत्रं पुष्पं फलं तोष्यं तो यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहतमस्रामि प्रयतात्मनः यत्करोषि यत्स्वामि यद्भोति ददासि यत् पश्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेव मोक्ष्यसे कर्मबन्धने संन्यासयोगयुक्तात्मा विमुक्ता मामुपैष्यसि समहं सर्वभूतेषु नो मे देव्यस्ति न प्रिय ये भजन्ति तु मा भक्त्या मयि तेषु चाप्यहम् अपि चेत् शूद्राचार भजते मामनन्यभाक् साधुरेव स्यमन्तव्य सम्यव्यवसितो हि स क्षिप्रं भवति धर्मात्मा शाश्वच्छन्ति निगच्छति कौन्तेय जानीहि न मे भक्त प्रणश्यति माहि पार्थ व्यपाश्रित्य ये स्युपापयोनयः स्त्रियो वेश्यास्तथा शूद्रास्तेऽपि यान्ति परं गतिम् किं पुनः ब्रह्मणां पुण्यभक्ता राजर्षयस्तथा अनित्यमोक्षसुखं लोकमिमं प्राप्य भजस्व माम् मन्मना भव मद्भक्त मद्धाजी मा नमस्कृतु कुरु मा वेश्यसि युक्तेव मात्मानं मत्परायणः। ओं तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु
ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे राजविद्यायां योगयोगो नाम त्रयोदश Shravan, will you do chapter 10? Yes, ma'am. रंजीता भाभी उसको चैप्टर 10 दे देते, उसको उतना ही आता है ना, फिर आप कर लीजिएगा। थैंक यू भाभी। डू श्रवण। भूय एव महाबाहो शृणु मे परमं वच ये ते हम प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुः सुरगणा प्रभवन्दा महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वशः यो मां स्मरति यो मामजमनाब्धिं च वेति लोकमहेश्वरम् असम्मूढ सता शूद्रं सर्वपापे प्रमुच्यते बुद्धिज्ञानमसंलोकं क्षमा सत्यं दमः शमः सुखं दुःखं भवो भाव भयं च भयमेव च अहिंसा समता तुष्टिस् तपोदानं यशो यशः भवन्ति भावभूतानां मत्त एव पृथक्वितः महर्षयः सप्त पूर्वे तपोदानं यशो यशः मानसा जाता येषां लोक इमां वच एतां विभूतिं योगं च मम यो वेति तत्त्वतः सोऽविकम्पेन योगेन युज्यति नात्र संशयः अहं सर्वस्य प्रभवः मत्तः सर्व प्रवर्तते इति मत्वा भजन्ते मां बुधा भावा समन्वितः मच्चित्ता मद्गतप्राणा बोधयन्तश्च परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां विभूतिं तेषां सततयुक्तानां भजतां प्रीतिपूर्वकम् ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषामेवानुकम्पात अहं ज्ञानमतमः नाशयामि आत्मभावस्तु ज्ञानदीपेन भास्वता अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यं महितेतेश देवान् मजं विभुम् आहुस्त्वा वृषयः सर्वे देवान् हिरण्यस्तदा असितो देवलो न स्वयं चैव भविष्यमे। Done, ma'am. सर्वमेतदृतं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवा न दानवा स्वयमेवात्मानं वेत्थ त्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते भक्त्युमहर्षेण दिव्याह्यात्म विभूतयः याभिर्विभूतिभिर्लोका नेमांस्त्वं व्याप्य तिष्ठसि कथं विद्यामहं योगिन्स् त्वं सदा परिचिन्तयन् केषु केषु च भावेषु
चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूय कथय तृप्तिर्हि शृण्वन्तो नास्ति मे मृतम्। श्री भगवान उवाच हन्त ते कथयिष्यामि दिव्याह्यात्मविभूतयः प्राधान्यतः कुरुत श्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशय स्थितः अहमादिश्च मध्यं च भूतानामन्त एव च अदित्यानामहं विष्णु ज्योतिषां रविरं सुमन् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां माम वेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषो यक्षरक्षसां वसूनां पावकश्चास्मि मेरुशिखरिणामहं पुरोधसां च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसामस्मि सागरः महर्षीणां भृगुरहं गिरामस्म्येकमक्षरं यज्ञानां जप यज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवसमश्वानां विद्धि माममृतोद्भवत् ऐरावतं गजेन्द्राणां नाराणां च नाराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसामहं पितॄणामर्यमा चास्मि यमः संयमतामहं प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षीणां पवनः पवतामस्मि रामः शस्त्रभृतामहं झषाणां मकरश्चास्मि स्रोतसामस्मि जाह्नवी सर्गाणामादिरन्तश्च मध्यं चैवाद्यमर्जुन अध्यात्मविद्यानां बाधप्रवदतामहम् अक्षराणामकरोऽस्मि द्वन्द्वः सामसिकस्य च अहमेवाक्षयकालो धाताहं विश्वतो मुखः मृत्यु सर्वहरश्चाहमुद्भवश्च भविष्यताम् कीर्तिः स्थिरवाक् च नारीणां स्मृतिर्मेधा धृतिः क्षमा बृहत् साम तथा साम्नं गायत्री छन्दसामहं मासानां मार्गशीर्षः मृत्यूनां कुसुमाकरः धूतं चलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहं वृष्णीनां देवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः कवीनामुशना कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषताम् मौनं चौवास्मि गुह्यानं ज्ञानं ज्ञानवतामहं यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यत् स्यात् मया भूतं चराचरं नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तुद्धे सतः प्रोक्तो विभूतेर्विस्तरो मया यद यद विभूतिमत् सत्वं श्रीमदुर्जितमेव वा
तत्देवा भगच्छ त्वं मम तेजोस संभवम् अथवा बहुनेतेन किं ज्ञातेन तवार्जुन विष्टभ्यामिदं कृष्ण मे कंसेन स्थितो जगत्। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विभूति योग नाम 10मोऽध्यायः। हरिं तत्सत् हरिं तत्सत् हरिं। ओम श्री परमात्मने नमः। अथ एकादशोऽध्यायः। अर्जुन उवाच मदनुग्रहाय परमं गुह्य मध्यात्म संगीतं यत् त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम भयाप्यो हि भूतानां श्रुतो विस्तरशो मया त्वतः कमलपत्राक्ष महात्म्यमपि चाव्ययम् एवमेतत् तथा यथार्थ त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभु योगेश्वरो ततो मे त्वं दर्शयात्मानमव्ययम्। श्री भगवान् उवाच पश्य मे पार्थ रूपाणि शतशोऽथसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्याश्चर्याणि भारत। इहैकस्थं जगत्कृष्णं पश्याद्य सचराचरं मम देहे गुडाकेश यच्चान्यद्द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि चेच्चक्षुः पश्य मे योगमेश्वरम्। संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमेश्वरम् अनेकवक्त्रनयनम् अनेकाधत्तदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोधतायुधम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखम् दिवि सूर्यसहस्रस्य भवेद् युगपदुस्थिता यदि भासदृशी सा स्याद् भासस्तस्य महात्मनः तत्रैकस्थं जगत्कृष्णं प्रविभक्तमनेकधा अपश्यत् देवदेवस्य शरीरे पाण्डवस्तदा ततः स विस्मयाभीष्टो ह्यष्टरोम धनञ्जय प्रणम्य शिरसा देवं कृताञ्जलिरभाषत्। अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्गान् ब्रह्माणस्मीशं कमलासनस्थं ऋषींश्च सर्वानुरङ्गाश्च दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वनोऽनन्तरूपं नान्तां न मध्यां न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप किरीटिनं गदिनं चक्रिणं च तेजो राशिं सर्वतो दीप्तिमन्त पश्यामि त्वां दुर्निरीक्षं समन्ताद् दीप्तानलार्कद्युतिमप्रमेयं त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानं त्वमव्ययः शाश्वत धर्मगुप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तं धावा पृथिव्योरिदमन्तरं हि
व्याप्तं त्वयेकेन दिशश्च सर्वा दृष्टवाद्भूतं रूपमुग्रं तवेदं लोकोत्रयं प्रव्यथितं महात्मन् अमीहि त्वं शूरसङ्घा विशन्ति केचिद्भीता प्रज्वलयो गृह्णन्ति स्वस्ति युक्त्वा महर्षि सिद्धसङ्घा स्तुवन्ति त्वं स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसुवो ये च साध्या विश्वेश्विनो मरुतश्चोष्मपाश्च गन्धर्वयख्यासुरसिद्धसङ्घा विख्यन्ते त्वां विस्मिताश्चैव सर्वे रूपं महते बहुवक्त्र नेत्रं महाबाहु बहुबाहुर्पादं बहुधरं बहुदंष्ट्राकरालं दृष्ट्वा लोका प्रव्यथितास्तथाहं नभस्पृशं दीप्तमनेकवर्णं व्यथाननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं च विन्दामि समं च विष्णु द्रष्ट्रां करालानि च ते मुखानि दृष्ट्वेव कालानलसन्निभानि दिशो न जाने न लभे च शर्म प्रसीद देवेश जगन्निवास उमी च त्वं धृतराष्ट्रस्य पुत्रा सर्वे सहेवा बनिपालसङ्घे भीष्मो द्रोणो सूतपुत्रस्तथासौ सहास्मदीयैरपि योधमुखे प्रवक्त्राणि ते त्वरमाणा विसन्ति दंष्ट्राकरालानि भयानकानि केचिद् विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गे यथा दनीनां बहवोऽम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीरा विशन्ति वक्त्राण्यभिज्वलन्ति यथा प्रदीप्तं ज्वलनं प्रतङ्गा विशन्ति नासाय समुद्धवेगा तथैव नासाय विशन्ति लोकाः तवापि वक्त्राणि समृद्धवेगा लेलीहसे ग्रसमानः समन्ताल् लोकान् समग्रान् वदनेर्ज्वलति तेजोभिरापूर्य जगत् समग्रं भासस्तवोग्रा प्रतपन्ति विष्णु आख्याहि मे को भवानुग्ररूपो नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम्। श्री भगवान उवाच कालोऽस्मि लोकक्षयकृत प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वं न भविष्यन्ति सर्वे एव स्थिता प्रत्यनीकेषु योद्धाः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् स्वराज्यं समृद्धं मयेवेते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाची द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मय्या हतां त्वं जयिमव्यथिष्ठा युद्धस्य जेतासि रणे सपत्नान्। संजय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमान
किरीटी नमस्कृत्वा भूय एव कृष्णं सगद्गदं भीतः प्रणम्य। अर्जुनोवाच स्थाने ऋषिकेश तव प्रकृत्या जगत् प्रहस्यत्यनुरज्यते च रक्ष्यांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः कस्माच्च तेन नमेरन्महात्मन् गरीयसे ब्रह्मणोऽप्यादिकर्ते अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेव पुरुष पुराणस्तमस्य विश्वस्य परं निधानं वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूप वायुर्यमोऽग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वं प्रतीतामहश्च नमो नमस्ते सुसहस्रकृत्वा पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादथ पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामित विक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्व सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति जानता महिमानं तवेदं मय्या प्रमादात् प्रणयेन वापि यच्चावहासात्मसत्कृतोऽसि विहारशय्यासन भोजनेषु एकोऽथवाप्यच्युत तत्समक्षं तत्क्षामये त्वामहमप्रमेयम् पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीया न त्वत्समोऽस्त्यभ्यधिकः कृतोऽन्यो लोकोत्रयेऽप्यप्रतिमप्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीश मीड्यं पितेव पुत्रस्य सखेव सख्यु प्रियः प्रियायार्हसि देव सोढुम् अदृष्टपूर्वं ह्यसितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटिनं गदीनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते। श्री भगवान उवाच मय्या प्रसन्नेन भवतवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं मन्ये त्वदन्येन न दृष्टपूर्वं न वेद यज्ञाध्ययनेन दानेर्न च क्रियाभिर्न तपोभिरुग्रेः एवं रूपः शक्यहं नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीर मा ते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरं मिदृङ्कममेदं व्यपेत विपीतमनाः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य। संजय उवाच इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूय आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा
अर्जुन उवाच दृष्टवेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सच्चेतः प्रकृतिं गतः। श्री भगवान उवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर् न तपसा न दानेन न चेज्यया शक्य एवं विदो द्रष्टुं दृष्ट्वा नसि मां यथा भक्त्या त्वनन्यया शक्य अहमेवं विधोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च पुनः परन्तप मत्कर्म कृत् मत्परो मद्भक्तः सङ्गवर्जितः निर्भेरः सर्वभूतेषु यः समापेति पाण्डव। ओम तत्सदिति श्रीमद्भगवद्गीतासु ब्रह्म विद्यायां योग शास्त्रे श्री कृष्ण अर्जुन संवादे विश्व रूप दर्शन योग नाम 11 अध्याय। हरिओम तत्सत। हरिओम तत्सत। रक्षा आंटी दीदी पढ़ लो 12वां। रक्षा आंटी पढ़ लेंगे। जय श्री कृष्ण। जय श्री कृष्ण। द्वादशोऽध्यायः। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्य योगवित्तमाः उवाच मय्यावेश मनो ये मां नित्ययुक्ता युपासते श्रद्धा परयोपेतास्ते मे युक्तात्मा मताः ये त्वक्षरं निर्देश्य मौ व्यक्तं पर्युपासते सर्वत्र गमचिन्तयं च कुटस्थमचलं ध्रुवम् सनियमेन्द्रियग्राम्यं सर्वत्र समबुद्धयः ये प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशो अधिकतरस्तेषां व्यक्ता सक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवदभिर्व्याप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यसमत्पराः अनन्येनैव योगेन मां ध्यायन्ते उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि नाचिरात् पार्थ मय्यावेशितचेतसां मय्येव मन आधस्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ध्रुवं न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छान्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथेत्युदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्म फलत्यागं ततः कुरु यतात्मवान् श्रेयो हि ध्यान अभ्यासात् ज्ञानध्यानं विशिष्यते ध्यानात् कर्म फलत्यागात् शान्ति त्यागात् अनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रेयः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखं क्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितर मनोबुद्धिर्यो मदभक्तः स मे प्रियः यस्मान् नो द्विजते लोको लोकान् द्विजते च यः हर्षामर्ष भयोद्वेग मुक्तो यः स च मे प्रियः अनपेक्षः शुचिर्दक्ष उदासीनो गतव्यथः
सर्वरंभा परित्यागी यो मदभक्त स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न कांक्षति शुभाशुभ परित्यागी भक्तिमानः स मे प्रियः समक्षत्रो च मित्रे च तथा मानापमानयोः शीतोष्ण सुखदुःखेषु समसंग विवर्जितः तुल्य निंदास्तुति मौनी संतुष्टो येन केनचित् अनिकेतः स्थिर मतिर्भक्त मान्ये प्रियो नरः ये तु धर्मामृतमिदं यथोक्तं परिपासते श्रद्धाना मत्परमा भक्तास्ते तीव ये प्रियः ओम तत्स इति श्री भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां सरोज भाभी आप अगले का 1 मिनट रक्षा दे। सरोज भाभी 13-14 पढ़ लीजिए। ओम श्री परमात्मने नमः। अथ त्रयोदश अध्याय। श्री भगवान उवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतन्दो वेत्ति तं प्रभु क्षेत्रज्ञ इति तद्विधिः क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रज्ञयोर्ज्ञानं यत् ज्ञानं मतं मम तत्क्षेत्रं यच यदृक्च यधिकारी यतश्च यत् स च यो यत् प्रभावश्च तत्सम असेन मे शृणु ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधौ पृथक् ब्रह्मसूत्रपदेश्चैव हेतुमद्भिर्निश्चितैः महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशेकं च पञ्चचेन्द्रियगोचरः इच्छा द्वेष सुखं दुःखं सङ्गातश्चेतना धृतिः एतत् क्षेत्रं समासेन सविकारमुदाह्यतम् अमानित्वमदामभित्वमहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः इन्द्रियार्थेषु वैराग्यमहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम् असक्तिर्नभिस्वङ्गः पुत्रदार गृह्यदिषु नित्यं च समचित्तत्वमिष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्य मरतिर्च न संसदि अध्यात्मज्ञाननित्यत्वं नित्यज्ञानार्थदर्शनम् एतज् ज्ञानमिति प्रक्तमज्ञानं यदतोऽन्यथा ज्ञायं यत्तत् प्रवक्ष्यामि यज्ञत्वा मृतमाश्रुते अनादिमत्परं ब्रह्म न सत्ता न सदुच्यते सर्वतः प्रणिपादं तत्सर्वतोऽखि शिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभूतैव निर्गुणं गुणभक्तृ च बहिरन्तश्च भूतानाम् अचरं चरमेव च सुखं तद्विज्ञेयं दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तमिव च स्थितं भूतर्भर्तु च तज्ज्ञेयं ग्रासिष्णु विष्णु च ज्योतिषामपि तमसः पुरमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितं
इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्धि ज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विद्धेयानादि उभावपि विकारश्च गुणंश्चैव विद्धि प्रकृति संभवान् कार्यकरण कर्तृत्वे हेतु प्रकृतिरुच्यते पुरुषः सुख दुःखानां भक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुक्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदा सद्यो निजन्मसुम् उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न च भूयभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मनः अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्वमजानन्तः श्रुत्वा न योऽभ्य उपासते तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः यावत् सञ्जायते कच्चित् सत्त्वं स्थावरजङ्गमं क्षेत्र ज्ञासंयोग तद्धिधि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनाशयन्तं यः पश्यति स पश्यति समं पश्यनि सर्वत्र समवस्थितमीश्वरं न हि नश्यात्मनात्मानं तत्तो यान्ति परं गतिं प्रकृतेव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानमकर्तारं स पश्यति यदा भूत पृथग्भावो मैकस्थमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा अन्नादित्वा निर्गुणं परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यति तथा यथा सर्वगतं सौख्यम्यादाकांशं नोपलिप्यते सर्वत्र अवस्थितो देहे यत्तथात्मन्योपलिप्यते यथा प्रकाश्यत्यक्कः कृष्णं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृष्णं प्रकाशयति भारत क्षेत्रज्ञयोर्येवमनन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्री कृष्ण अर्जुन संवादे क्षेत्र ज्ञान विभाग योगो नाम त्रयोदशोऽध्याय हरिं तत्सत् श्री कृष्णार्पणमस्तु श्री कृष्ण ओम श्री परमात्मने नमः। अथ चतुर्दशोऽध्यायः श्री भगवान् उवाच परमं भूयः प्रवक्ष्यामि ज्ञानमुत्तमं यच ज्ञात्वा मुनयः सर्वपरं सिद्धिमितो गताः इदं ज्ञानमुपाश्रित्य मम साधमर्यमागताः सर्गेऽपि नोपजायन्ते प्रलयेन व्यथन्ति च मम योनिर्महद्ब्रह्म तस्मिन्नाभं दधाम्यहं सम्भवः सर्वभूतानां तत्तो भवति भारत सर्वयोनिषु कौन्तेय मुक्तयः सम्भवन्ति यः तासां ब्रह्म महद्धोनिरहं बीजप्रदापिता सत्त्वं राजस्तम इति गुणः प्रकृति संभवः निबध्नान्ति महाबाहु देहे देहि नामव्ययम् तत्र सत्त्वं निर्मलत्वं प्रकाशकमनामयं सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजोद्रगात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तानि बध्नाति कौन्तेय कर्मसङ्गेन देहिनः तमसत्त्वज्ञानजं विद्धि मोहन सर्वदेहिनां
प्रमादालस्य निन्द्राभिस्तनिबध्नाति भारत सत्त्वं सुखे संजयति रजः कर्माणि भारत ज्ञानमावृत्य तु तमः प्रमादे संजयत्युतम् रजोस्तमश्चाभिभूय सत्त्वं भवति भारत रजः सत्त्वं तमश्चैव तमः सत्त्वं रजस्तथा सर्वे द्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्याधिबुद्धं तत्सत्त्वमित्युक्तम् लोभः प्रभृतिरारम्भः कर्मणामशमः स्पृहा रजोस्येतानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रभृतिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वं प्रवृद्धे तु प्रलयं याति देहभुक् तद्दूतामभिदं लोकान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गीषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सकृता स्याहुः सात्विकं निर्मलं फलं राजसस्तु फलं दुःखम् अज्ञानं तमसः फलं सत्त्वा संजायते ज्ञानं राजसो लोभ एव च प्रमादो मोहो तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये नितिष्ठन्ति राजसः जघ्नं गुणवृत्तिस्था अधो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतानातीत्य त्रिन्देहि देह समुद्भवन् जन्म मृत्यु जरा दुःखै विमुक्तो मृतमश्नुते अर्जुन उवाच केलिङ्गे स्त्रीन् गुणानेतानातीतो भवति प्रभो किमाचारः कथं चेतन् स्त्रीन् गुणानातिवर्तते श्रीभगवान् उवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि नानिवृत्तानि काञ्चिति उदासीन बदासीन गुणैर्यो न विचलयेत् गुणा वर्तन्त इत्येव योऽवतिष्ठन्ति नङ्गते सम दुःख सुखः स्वस्थः समलोष्ट समकश्चनः तुल्यप्रिय प्रियो धीरस्तुल्य निन्दात्मा संस्तुतिः मानपामानयोस्तुल्यस्तुल्यो मित्ररिपक्षयोः सर्वरम्भ परित्यागी गुणातीतः स उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते स गुणान् समतीत्ये तान् ब्रह्म भूयाय कल्पते ब्राह्मणो हि प्रतिष्ठाः ममृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे कृष्ण अर्जुन संवादे ज्ञानत्रय विभाग योगो नाम आभा भाभी आप पढ़ेंगे चैप्टर 15। आभा भाभी। हंस आंटी आप पढ़ लीजिए। हाँ मैं पढ़ती हूँ। हाँ कौन सा चैप्टर बोल रहे हैं? 15वां पढ़ती हूँ। वंदना जी मैं पढ़ रही हूँ। हाँ वंदना भाभी पढ़ना 15वां। आप 16वां पढ़ लेना। आभा भाभी आप 16वां पढ़ लेना। मैं पढ़ती हूँ। ओके। श्री परमात्मने नमः। अथ पंचोदशोऽध्याय। श्री भगवानुवाच ऊर्ध्व मूल मध्ये शाखा मश्वतां प्राहुरव्ययं छन्दांसि यस्य प्रणानि यस्तं वेद स वेदवित्
अधश्चोर्ध्वं प्रसितास्तस्य शाखा गुणप्रवधा विषयप्रवाला अधस्य मूलानि जनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्य ये तथोपलभते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेन सविरूढमूल वसंशस्त्रेण दृढेन चित्वा तथा पदं तत्परिमार्गी गच्छं यस्मिन् गता न निवर्तन्ति भूय तमेव चाद्यं पुरुषं प्रपदे यथा प्रवृत्ति प्रसृता पुराणी निर्माण मोहाजित संग दोषा अध्यात्म नित्या विनिवृत्त कामा द्वंद्व वैर मुक्ता सुख दुख संगैर गच्छ छन तय मूढ़ा पदमव्ययम् तत् न तद भासते सूर्य न शशांको न पावका यद गत्वा न निर्वतन्ते तद धाम परमं मम वाशु जीवलोके जीवभूता सनातन मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कृशति शरीरं यद वाप्नोति यत् चापयुत्क्रामितिश रहितव्यतानि संयाति वायुर्गन्धानि वाशात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामान्तं स्थितं वापि गुणचानं वा गुणान्वितं विमूढा नानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषा यत्तन्तो योगिनश्चैनं पश्यन्ते तं नैवस्थितं यत्तन्तोपयकृतात्मनो नैनो पश्यन्त च चेतसा यदादित्यगतं तेजो जगद्भासते किलं यत् चन्द्रमसि यत् चाग्नो तत्तेजो विद्धि मामहकं गामाविश्या च भूतानि धारयामि यः मोजसा पुष्णामि चोदशी सर्वा सोमो भूत्वा